शमायुष्यमारोग्यमायथा शोभामानं मय्यते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः यो वैतां ब्रह्मणो वेद अमृतेनामृतां पुरीं तस्मै ब्रह्मज ब्रह्माज आयुर्कीर्तिं प्रजां ददुः भागदेनैवैनं प्रणयते ब्राह्मणार्थेन उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवता वृद्धरति यावदेवै देवतास्ताः सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्यो दिवे दिवे नमस्कुर्यान्नाः श्रीरं कीर्तयेदेधा एव देवता प्रीणाति पर्याप्यानन्दरायाय सर्वस्तोमोदिरात्रौ तमः सर्वस्याप्यै सर्वस्य नित्यै सर्वमेव तेनाप्नोति सर्वं जयति पश्यति पुत्रं पश्यति पौत्रं प्रजया पशुभिर्मिथुने जायते यस्यैवं विदुषोऽग्निहोत्रं जुह्वति यौतेन देवं वेद शतमानं भवति शतायुः पुरुषश्रुतेन्द्रिय आयुष्येन्द्रिये प्रतिष्ठति लक्ष्मी नारसिंह परिपूर्णानुग्रह प्रसाद सिद्धिरस्तु आरोग्य सिद्धिरस्तु मनोभीष्ट फल सिद्धिरस्तु।